गच्छन् पिपीलिको याति योजनानां शतान्यपि अगच्छन् वैनतेयोऽपि पदमेकं न गच्छति। गच्छन्ती इयं साप्ताहिकी श्रृङ्खलापि नितनवीनतां स्पृशति। तावत् नवीनेन अंकेन पल्लविते पुष्पिते च साप्ताहिकीति कार्यक्रमे भवतां समेषाम् अभिवादनं नमस्करोमि। अहं कार्यक्रमस्यास्य उद्घोषिका निधिः तिवारी। श्रोतारः, कस्यचिदपि कार्यक्रमस्यारम्भे मङ्गलवचनानां गीतानां परम्परां वयं पश्यामः, येन हि शुभकार्येण मङ्गलं निश्चप्रचं भवति। तर्हि सुभाषितक्रमेऽपि निधिझा मङ्गलात्मकं वचनं कथयति। आयान्तु, अङ्गीकुर्वन्तु एनं प्रभागम्। आयुषः क्षण एकोऽपि सर्वरत्नैर्न लभ्यते, नीयते तद्वृथा येन प्रमादः सुमहानहो। अर्थात सब रत्न देने पर भी जीवन का एक क्षण भी वापस नहीं मिलता। ऐसे जीवन के क्षण जो निरर्थक ही खर्च कर रहे हैं, वे कितनी बड़ी गलती कर रहे हैं। धन्यवादाः भवत्यै। प्रियाः बान्धवाः, कार्यक्रमस्य आभूषणं प्रसङ्गो भवति। तदर्थं प्रसङ्गानुभागं गायति अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। चन्दन चर्चित नील कलेवर पीतवसन वनमाले, चन्दन चर्चित नील कलेवर पीतवसन वनमाले, केली चलन मणिकुण्डल मण्डित गण्डयुग स्मितशाले, हरिरिह मुग्ध वधू निकरे विलासिनी विलसति केली परे, आपि विलास विलोल विलोचन खेलन जनित मनोजम्, ध्यायति मुग्धवधू अधिकम् मधुसूदन वदन सरोजम्, ध्यायति मुग्धवधूरधिकम् मधुसूदन वदन सरोजम्, हरिरिह मुग्धवधू निकरे विलासिनी विलसति केली परे। साधुवादाः भवति। प्रियमित्राणि, सम्प्रति प्रभागो विद्यते साप्ताहिकी वार्तायाः वृत्तमिदम् अल्पसमये एव कथयति मम सहयोगिनी सुषमा कुमारी। तेलंगानायां विधानसभीय निर्वाचनानां कृते शान्तिपूर्ण मतदानाय प्रचाराभियानं द्रुतगत्या प्रचलति। प्रधानमन्त्रिणा नरेन्द्र मोदिनोक्तं यत् विकसित भारतस्य संकल्पः चतुर्षु स्तम्भेषु संस्थितः। ते च महिलाः, यूनः, कृषकाः, निर्धनाः च सन्ति। प्रधानमन्त्रिणा प्रोक्तं यत् भारतस्य G20 अध्यक्षतायां बहुपक्षीय विवादः दृढं जातम्। विकासशील अल्प विकसित देशानाम् ऐक्यभावः सशक्तो जातः। समावेशी विकासः च दृढायते। विवर्धित ऋतु संकटम् अपाकर्तुम् उच्च महत्वाकांक्षायाः आह्वानं सहैव COP28 इति शिखरोपवेशनं दुबई नगरे समारब्धम्। इस्राएल आतंकवादी समूह हमास संघर्ष विरामं दिवसात्मकं विवर्धनाय
सहमतिः जाता। भवत्यै धन्यवादाः। श्रोतारः, भवतां ज्ञानसंवर्धने अस्मिन् ज्ञानविज्ञानप्रभागे उपस्थितो वर्तन्ते सम्प्रति जयप्रकाश नारायण विश्वविद्यालये संस्कृतविभागाध्यक्षः प्रोफेसर वैद्यनाथ मिश्र महोदयाः। तैः सह संवादं करोति मम सहयोगी पुनीत त्रिपाठी। नमो नमः। अद्य अस्माभिः सह संवादाय समुपस्थिताः सन्ति जयप्रकाश नारायण विश्वविद्यालये संस्कृत विभागाध्यक्षः प्रोफेसर वैद्यनाथ मिश्र महोदयः। महोदयः, आकाशवाण्याः पक्षतः अहं पुनीत त्रिपाठी भवतां स्वागतं करोमि। महोदयः, संस्कृते कथं रुचिः भवतां? कृपया प्रतिपाद्यताम्। नमो नमः। मम रुचिः संस्कृते बाल्यकालतः एव अस्ति। यदा ग्रामे पंडिताः परस्परं संस्कृतं वदन्ति स्म तदा मम मनसि अपि स्पृहा जागर्ति स्म। तस्मात् कारणात् मम रुचिः संस्कृते प्रवृत्ता। अस्तु महोदयः, भवद्भिः व्याकरणे स्त्री प्रत्ययस्य व्याख्या विहिता। स्त्री प्रत्ययस्य वैशिष्ट्यं किम्? आम्, मया वैयाकरण सिद्धांत कौमुदी स्त्री प्रत्यय प्रकरणम् आधृत्य एकः ग्रन्थः प्रणीतः। तत्र सरल संस्कृत व्याख्या, सरल हिंदी व्याख्या च कृता। अत्र प्रतिसूत्रं पदच्छेदः, समास विग्रहः, अनुवृत्तिः, सूत्रबलेन सूत्रस्य सामान्यार्थः, ततः विशेषार्थः, पुनः उदाहरणम्, उदाहरणे प्रयोगस्य सिद्धिः, सूत्रद्वारा प्रायः सर्वेषां सूत्राणां तत्र समावेशो भवति। पुनः हिंदी व्याख्या क्रियते। स्त्री प्रत्ययानां विशिष्टं स्थानमस्ति, यतोहि यः प्रत्ययः स्त्रीत्वम् अर्थं बोधयति सः स्त्री प्रत्ययः। बाल्यम् एकः भावः, बाले बाल्यमस्ति। तो बाल्ययुक्त पुरुषः बालः, अतेनैव बाल्येन युक्ता स्त्री बाला बालिका वा। तो स्त्री प्रत्ययः कस्माच्चित् अपि प्रातिपदिकात् स्त्रीत्वम् अर्थं बोधयितुं प्रवर्तते। तत्रापि वैशिष्ट्यं दृश्यते। यथा आचार्याणि, आचार्या या स्वयं अध्यापयति सा आचार्या कथ्यते। तो अत्र अर्थवैशिष्ट्यमपि भवति। स्त्री प्रत्ययानां सन्दर्भे मया भाषावैज्ञानिकम् अध्ययनं कृतमस्ति। तत्र ध्वनिदृष्ट्या, अर्थदृष्ट्या, आकृतिविज्ञानदृष्ट्या, वाक्यविज्ञानदृष्ट्या अनेकानि तथ्यानि समायान्ति। महोदयः, भवन्तः संस्कृत सुधर्मा वार्तापत्रस्य संरक्षकः सम्पादकश्च। किम् अनुभूयते अस्ति वा अवसरः भविभ्यः युवभ्यः संस्कृत पत्रकारितायाम्? आम्, अहम् अक्षरवाणी इति साप्ताहिक संस्कृत वार्तापत्रस्य संरक्षकः सम्पादकः अस्मि। निश्चित रूपेण संस्कृतस्य प्रचाराय प्रसाराय एतादृशस्य वार्तापत्रस्य आवश्यकता अस्ति। आधुनिकाः ये युवानः सन्ति तेषां कृते अपि यत्र अवसरः अस्ति, ते यदि अस्मिन् क्षेत्रे कार्यं कुर्वन्ति तर्हि सर्वत्र प्रसिद्धिः भविष्यति। महोदयः, सर्वेपि जानन्ति यत् इदानीम् एव षष्ठीव्रतस्य समयः आसीत्। भवान् बिहारभूमितः। अस्य व्रतस्य वैशिष्ट्यं गीतेन कथयन्तु। अधुनैव षष्ठीव्रतं व्यतीतमस्ति। तत्रापि मम भक्तमनः कथयति। चराचर जगतो हि आत्मा सूर्यो देवो वरः, सूर्यो देवो वरः। चराचर जगतो हि आत्मा
सूर्यो देवो वरः सहाय भवतु स आदित्यः सूर्यः सहस्रकरः सूर्यः सहस्रकरः सहाय भवतु स आदित्यः सूर्यः सहस्रकरः सूर्यः सहस्रकरः। भवद्भिः राष्ट्रदेवो भव इति पुस्तकं लिखितं। का भवान् उद्धृता? अस्तु, राष्ट्रदेवो भव इति एकः गीतसङ्ग्रहो वर्तते मम। प्रायः 16 गीतानां सङ्ग्रहो वर्तते। राष्ट्रदेवो भव एका काव्यावलिः वर्तते, कव्वाली इति अस्ति। मम मनसि भावना आगता यत् मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव अस्माकम् उपनिषदां शाश्वत सन्देशः, गुरुपदेशः। तत्र आधुनिक संदर्भे प्रत्येक देशवासी राष्ट्रदेवो भव भवतु इति संदेशम् उपदेशं संचिन्त्य मया कथ्यते राष्ट्रदेवो भव। किन्तु अत्र वैशिष्ट्यं वर्तते यत् राष्ट्रदेवो भव शैल्या कव्वाली वर्तते। यथा अत्र कथ्यते, तत्र शेर पठ्यते, कस्य जनस्य जन्मग्रहणं सार्थकं भवति भूतले। प्रश्नः, कस्य जनस्य जन्मग्रहणं सार्थकं भवति भूतले। उत्तरमस्ति, सेवां करोति देशस्य, सेवां करोति देशस्य सार्थकं तस्य जीवनम्। अतः राष्ट्रदेवो भव, राष्ट्रदेवो भव, राष्ट्रदेवो भव, राष्ट्रदेवो भव, राष्ट्रदेवः स्वकीयम्, राष्ट्रदेवः स्वकीयं प्रियं भारतं। राष्ट्रदेवो भव, राष्ट्रदेवो भव, राष्ट्रदेवो भव। अन्तरा वर्तते विश्वमध्ये क एतादृशः रम्य भारत देशो यथा तादृशः। ऋतुः यत्र सर्वः सदा राजते, पुण्यगङ्गादि नद्याः जलं पूज्यते। वनानां गिरीणां छटा रमणीया, वनानां गिरीणां छटा रमणीया, कोकिलानां कुकुशदा कमनीया। मयूरस्य नृत्यं भ्रमरगुञ्जनं च, मयूरस्य नृत्यं भ्रमरगुञ्जनं च, मनोहारि सर्वत्र दृश्यं सुदृश्यम्। तद्विहाय मित्र कथं गच्छसि, तद्विहाय मित्र कथं गच्छसि। राष्ट्रदेवः स्वकीयम्, राष्ट्रदेवः स्वकीयं प्रियं भारतं। राष्ट्रदेवो भव, राष्ट्रदेवो भव। एवमेव अस्ति। धन्यवादः महोदय। भवद्भिः आकाशवाण्याः कृते समयः प्रदत्तः। धन्यवादः। भूरिशः धन्यवादाः भवद्भ्यः। श्रोतारः, बालानां सुखबोधाय ज्ञानानुरञ्जनाय च समागतः सम्प्रति बालवल्लरी प्रभागः। प्रभागोऽयं सारल्येन प्रवदति मम सहयोगिनी
साधना शर्मा। बालाः भवन्तः संस्कृतं वदन्ति, संस्कृतं पठन्ति, इदानीं पठत संस्कृतं, वदत संस्कृतं गीतम् अहं श्रावयामि। संस्कृतभारत्याः इदं गीतं वर्तते मंजुनाथ शर्मणा विरचितम्। पठत संस्कृतं, वदत संस्कृतं, लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि। पठत संस्कृतं, वदत संस्कृतं, ज्ञानवैभवम् वेदवाङ्मयम्, लसति यत्र भवभयापहारि मुनिविरार्जितम्। पठत संस्कृतं, वदत संस्कृतं, यद्विना जना नैव जानते, भारतीय संस्कृतिं सनातनाभिधाम्बरम्। पठत संस्कृतं, वदत संस्कृतं, जयतु संस्कृतं, संस्कृतिस्तथा जयतु संस्कृतं, संस्कृतिस्तथा। संस्कृतस्य संस्कृतिश्च प्रणनया च मनुकुलम्। जयतु संस्कृतं, जयतु संस्कृतं, पठतु संस्कृतं, वदतु संस्कृतं। साधोक्तं भवत्या। मित्राणि, भारतं विविधतायाम् एकतायै ज्ञायते। एतदर्थं भाषाः अपि भिन्नाः सन्त्येव। तदापि भाषायाम् ऐक्यभावं प्रदर्शयति वाक्यानां माध्यमेन मम सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति भारतीय नौसेना ऐतिह्यं 400 वर्ष पुरातनमस्ति। पहला वाक्य है भारतीय नौसेना का इतिहास 400 साल पुराना है। राजस्थानी में भारतीय नौसेना रो इतिहास 400 साल पुराणो है। द्वितीयं वाक्यमस्ति डिसेम्बर मासस्य चतुर्थे दिने नौसेना दिवसः परिपाल्यते। दूसरा वाक्य है 4 दिसंबर को भारतीय नौसेना दिवस मनाया जाता है। राजस्थानी में 4 दिसंबर रा भारतीय नौसेना दिवस मनायो जावे। तृतीयं वाक्यमस्ति 12+16 वर्षे ईस्ट इंडिया कंपनी इत्यनेन समवायेन भारतीय नौसेना संगठिता। तीसरा वाक्य है सन 1612 ईस्वी में ईस्ट इंडिया कंपनी ने इसकी स्थापना की थी। राजस्थानी में इरी स्थापना सन 1612 ईस्वी मोए ईस्ट इंडिया कंपनी कीनी। चतुर्थं वाक्यमस्ति शन्नो वरुणः भारतीय नौसेनायाः ध्येय वाक्यमस्ति। चौथा वाक्य है शन्नो वरुणः भारतीय नौसेना का ध्येय वाक्य है। राजस्थानी में शन्नो वरुणः भारतीय नौसेनारो ध्येय वाक्य है। पंचमं वाक्यमस्ति इदं वाक्यं तैत्तिरीयोपनिषदः शांति प्रार्थनायाः स्वीकृतम्। पांचवा वाक्य है यह वाक्य तैत्तिरीय उपनिषद के शांति प्रार्थना से लिया गया है। राजस्थानी में ओ वाक्य तैत्तिरीय उपनिषदरा शांति प्रार्थनासु संकलित कीनी गियो। धन्यवादाः। साधु कथितवती भवति। प्रियाः श्रोतृवृन्दाः, सम्प्रति कालो समागतः समापनस्य। कार्यक्रमस्यास्य विषये भवतां समेषां प्रतिपुष्टिः अस्माकं कृते प्रेरणादायिनी वर्तते। अतः sanskritsaaptahiki@gmail.com संकेते स्वविचारं, जिज्ञासां च कथयन् अस्मान् उपकुर्वन्तु इति। अग्रिमे अंके नवीनाङ्कम् आदाय पुनर्मिलामः। तावत्पर्यन्तं शुभं मंगलं। नमो नमः।